द्वादशगृहीतेन आज्येन सृजम्बूरयत्ता एकम् द्वे त्रीणि चत्वारि पञ्च षड् सप्त अष्टौ नव दश एकादश द्वादश इत्याज्यं गृहीत्वा ओम सप्तदे अग्ने समिधः सप्तजिह्वा सप्तऋषयः सप्तधाम प्रियाणि सप्तहोत्रा सप्तधात्वा यजन्ते सप्तयोनीरापणस्व घृतेन स्वाहा अग्नये सप्तपद इदं मम पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति मूर्धानं दिवो अर्घं पृथिव्या वैश्वानरमुदाय जातमध्यं कविकं सम्राजपतिरञ्जनानामासन्नापात्रं जनयन्त देवाः याः फलनीया फला पुष्पायाश्च पुष्पिणीः बृहस्पति प्रसूतास्तानो विञ्चन्त्वगुं हसस्वाहा हर नमः पार्वतीपतये हर महादेव हर ओम अग्नाविष्णु सजोषसा यमावर्धन्तु भाङ्गिरः यम्नैर्वाजेभिरागतम् राज्ञी विराज्ञी सम्राज्ञी स्वराज्ञी अर्जुष्योदिः तपोहरोभाः अग्निः सोमो बृहस्पतिः विश्वे देवाभिमनस्य गोपाः ते सर्वे सङ्गच्छ इदम् मे तावतावचः अयज्ञश्च ममतयोरधीनाम् भूर्भुवस्व स्वाहा हर नमः पार्वतीपतये हर हर महादेव हर जय जगदम्बे भक्तवत्सले परात्परे परमपावनी विश्वजननी लोकपूजिते कल्याणहेतवे माता महाराज्ञी की जय हनुमतेन्मगुस्ताः सरस्वतेन्मगुस्ताः एव सवितस्तासावीः संवत्सर मार्जयन्तं येन देवाः पवित्रेण आत्मानं प्रदयता आदनः प्रधारेण भावं यत्नन्दनाभ्राधवत्तिं ब्रह्मणेः इन्द्रस्य नीते सहनापराधो समस्या वर्णस्मीच्छया आजमराजाः प्रमाभिष्णादमादादवेदामोदयन्त्यापनातु समुद्रं दक्षिणाक्षद्रप्रजया भूयासम् अपराधे समर्पयः अञ्जलोपूर्णपात्रमाण युधेरेदयवास्यां प्रजान् ददाति प्रजयाहिमनुष्टः पूर्णः मुखं क्षतान् शैरसि धारयेत् ब्रह्माणं बोधयामि ब्रह्मन् वरन्ते ब्रह्मन् वरन्ते ददामि भवत्प्रद ब्रह्मप्रदक्षिणां भवत्साः परमिदहिरण्यं दुभ्यमहं सम्प्रददे नमः तेजस्वी यशस्वी ब्रह्मवृत्तिः भवति विघ्नाय दे प्रागादिविस्तरणायुत्तरे विसृजेत् प्रागादिविस्तरणायुत्तरे विसृजेत् पुनरणं कृत्या अग्नये नमः हतवः नमः हताशने नमः कृष्णवर्धने नमः देवमुखाय नमः सप्तदिक्पाय नमः वैश्वानराय नमः जातवेदसे नमः
अनेन श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी श्री चंडी परदेवता प्रीत्यर्थम पूर्वांग उत्तरांग सहित चंडी सप्तशती महामंत्र हवनेन मंडप देवता महामंत्र हवनेन भगवान सर्वात्मकः एतत्फलं सर्वंसि यज्ञेश्वरार्पणमस्तु एतत्फलं यज्ञेश्वरस्तु प्रीणातु అందరూ కూడా యజ్ఞేశ్వరుడికి నమస్కారం చేసి చెప్పండి. స్వస్తి శ్రద్ధాం మేధాం యశః ప్రజ్ఞాం విద్యాం బుద్ధిం శ్రియం బలం ఆయుష్యం తేజః ఆరోగ్యం దేహి మే హవ్యవాహన శ్రియం దేహి మే హవ్యవాహన అపరాధ సహస్రాణి క్రియంతే అహర్నిశం మయా దాసోయం ఇతి మాం మత్వా క్షమస్వ యజ్ఞేశ్వరాయ నమః సర్వ అపరాధ క్షమాపణ నమస్కారాన్ సమర్పయామి.